इदम् आकाशवाण्याः दिल्ली केन्द्रमस्ति। संस्कृतसौरभं कार्यक्रम अन्तर्गते वार्ता श्रूयन्ताम्, यस्य विषयः अस्ति विदेशेषु संस्कृतस्य प्रतिष्ठा। वार्ताकारः च अस्ति सचिन कुमार खण्डेलवाला। अयि भो मान्या, यदि सम्पूर्णस्य ब्रह्माण्डस्य सन्दर्भे वयं पश्यामः तर्हि अस्मिन् ब्रह्माण्डे बहवः उपग्रहाः सन्ति। तेषु उपग्रहेषु वयं सर्वे मानवाः पृथ्वी इति उपग्रहे जीवामः। पृथिव्याः उपग्रहे बहवः देशाः सन्ति, परन्तु तेषु देशेषु अस्माकं भारतदेशः अस्ति विशिष्टः देशः। यतोहि उत्तरं यत् समुद्रस्य हिमाद्रश्चैव दक्षिणं वर्षं तद् भारतं नाम भारती यत्र सन्तति। मान्या, यदि वयं भारतस्य प्रतिष्ठायाः विषये वदामः तर्हि भारतस्य ऐतिहासिकदृष्टिकोणं तस्य धरोहरं च दृष्ट्वा वयं मन्यामहे यत् भारतस्य भव्येषु पक्षेषु समग्रविश्वस्य अपेक्षायां विशिष्टता अस्ति। तद्यथा गायन्ति देवा किल गीतकानि धन्यास्तु ते भारतभूमिभागे स्वर्गापवर्गासपदमार्गभूते भवन्ति भूयः पुरुषः सुरत्वात्। किन्तु मुख्यतया भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। तथा च उक्तमपि संस्कृतेन सुपन्नं भारतं भारतम् उच्यते, संस्कृतेन विना देशः केवलं च इंडिया उच्यते। प्रिय महोदय, वयं जानीमः यत् संस्कृतभाषा अस्माकं देशस्य प्राचीनतमा भाषा अस्ति, तथा च अस्माकं सभ्यतायाः प्रतीकम् अस्ति। अस्माकं सर्वासु भाषासु संस्कृतभाषा गङ्गा इव अस्ति। अस्यां भाषायां वेददर्शनं, रामायणं, महाभारतम् इत्यादीनि विशेषग्रन्थाः सन्ति। उपर्युक्तेन वर्णेन संस्कृतस्य महत्त्वं तु स्पष्टं, परन्तु इदानीं मुख्यविषयः अस्माकम् अस्ति विदेशेषु संस्कृतस्य प्रतिष्ठायाः विषयः। अस्मिन् विषये उपरि इदानीं वयं चर्चां कुर्मः। विदेशेषु संस्कृतस्य प्रतिष्ठा अद्वितीयः विषयः अस्ति। भारतीयसाहित्यस्य, दर्शनस्य, धार्मिकपरम्परायाः च अभिन्नं भागं संस्कृतं विदेशेषु अपि आकर्षणस्य महत्त्वस्य च केन्द्रं वर्तते। एषा भाषा प्रामाणिकता, तात्कालिकता, निपुणता च इति कारणेन विश्वव्यापी रूपेण स्वीकृता अस्ति। विदेशेषु विश्वविद्यालयेषु विशेषतया संस्कृतस्य अध्ययनस्य प्रचारः क्रियते। यस्मात् कारणात् यूनाम् अस्याः अमृतभाषायाः सार्थकशृङ्गारपक्षम् अवगन्तुम् अवसरं प्राप्नोति। संस्कृतस्य अद्वितीयव्याकरणं, भाषाकौशलं च विश्वे सर्वत्र उच्चशिक्षाक्षेत्रे महत्त्वपूर्णं स्थानं सृजति। वैदेशीयाः छात्राः संस्कृतद्वारा भारतीयसाहित्यं, दर्शनं, धरोहरं च अवगच्छन्ति, प्रेरणां च लभन्ते। इयं भाषा सांस्कृतिकभाषिकसेतुरूपेण दृश्यते, यत् भिन्नानां सांस्कृतिकपरम्पराणाम् एकत्र संयोजनाय साहाय्यं कुर्वन् अस्ति। विदेशेषु संस्कृतस्य प्रतिष्ठायाः कारणात् भारतीयसाहित्यस्य, समकालीनविज्ञानस्य, धर्मस्य च महत्त्वपूर्णतया प्रचारः अभवत्। अतः सार्वत्रिक सांस्कृतिक विनिमयस्य प्रचारः अभवत्। विदेशेषु संस्कृतस्य प्रतिष्ठा महत्त्वपूर्णः, यतः एतत् भारतीय सांस्कृतिक विरासतां महत्त्वपूर्णं भागमस्ति। संस्कृतस्य अमूर्तसौन्दर्यं, भाषाकौशलं, चिन्तनशीलता च विदेशीयसमुदायेषु स्वकीया तादात्म्यं निर्मितवती अस्ति। अन्ताराष्ट्रीयभाषा अपि इति गण्यते। भाषाणां मध्ये सम्बन्धः च प्रवर्धयति। विज्ञान प्रौद्योगिका एकतायाः सन्देशं विश्वाय ददाति। संस्कृतस्य आदानप्रदानाय सिद्धान्तैः वैदेशीयविद्यालयः, शोधसंस्था च प्रेरितः, येन भारतीयसभ्यतया घनिष्ठः सम्बन्धः भवितुम् अर्हति। वर्तमानकाले वैश्विकरूपेण संस्कृतस्य लोकप्रियता महती वर्धिता अस्ति।
संस्कृत निबंधे प्रयुक्ते भाषा विज्ञाने योगे धर्माभ्यासे साहित्ये च अद्वितीय प्रवाहस्य प्रतीकम् इति दृश्यते। विदेशेषु विश्वविद्यालयेषु संस्कृत पाठ्यक्रमस्य भागः वर्धमानः अस्ति, यस्य कारणात् अन्ताराष्ट्रीय स्तरस्य भाषायाः महत्त्वं भवति। महत्त्वपूर्ण संस्कृत ग्रन्थानाम् आङ्ग्लादिभाषासु अनुवादः अपि अस्य प्रसारणे सहायकः अस्ति। यस्मात् कारणात् विश्व संस्कृति विरासतां प्रति अग्रे गच्छति। सम्प्रति वैश्विकरूपेण संस्कृतस्य लोकप्रियता महती वर्धिता अस्ति। इयं भाषा न केवलं भारतीय साहित्यस्य सभ्यतायाः च प्रतीकं भवति, अपि तु विदेशेषु विश्वविद्यालयेषु अपि अस्याः गहनतायाः अध्ययनं क्रियते। संस्कृतेन वेदान्त, योग इत्यादीनां विषयाणां मानवतायाः विकासे भूमिका अस्ति। वैदेशीयाः छात्राः अपि अस्य माध्यमेन ज्ञानस्य धार्मिकताया च आदानप्रदानस्य अवगमने रुचिं प्रदर्शयन्ति। तत्परिणामानाम् अनुवादानां संशोधनानां सम्मेलनानां च माध्यमेन विश्वे संस्कृतं प्रस्तुतं भवति, येन संस्कृतं गहन सांस्कृतिक विनयस्य स्रोतः भवति। अनेन माध्यमेन भारतीय समाजस्य मौलिकभूमिकायाः सिद्धान्तानां विचारशीलतायाः च संवेदनशीलः अध्ययनः अपि क्रियते, यस्य कारणेन स गहनस्य समृद्धस्य च ज्ञानस्य स्रोतः भवति। संस्कृतं सम्प्रति वैश्विकरूपेण स्वकीर्तिं वर्धयति। तस्य महत्त्वपूर्णा भूमिका भाषा साहित्य धर्मेषु च आधुनिक विज्ञान प्रौद्योगिक्या क्षेत्रे अपि संस्कृतस्य प्रयोगः भवति। शब्द संग्रहस्य ज्ञानस्य च सम्बन्धं दर्शयति। संस्कृतस्य अद्भुतं व्याकरणं दर्शनं च आधुनिक संशोधनस्य योगदानं कृतवान्, यस्य कारणात् एषा अद्वितीय भाषा इति गण्यते। उपयुक्तैः वचनैः स्पष्टं भवति यत् विश्वे संस्कृतस्य महती प्रतिष्ठा अस्ति, परन्तु मम वचनम् इतोपि स्पष्टतया स्पष्टीकर्तुं भवतां समक्षं केचन तथ्यानि प्रस्तुतं करोमि, येन माध्यमेन सम्पूर्णतया स्पष्टं भविष्यति यत् संस्कृतभाषा जगति अतीव महत्त्वपूर्णा अस्ति। वर्तमानसन्दर्भे इत्यस्य प्रतिष्ठा अपि बहु वर्धिता अस्ति। तद् यथा इंग्लैंड देशस्य 4 विश्वविद्यालयेषु संस्कृतस्य अध्ययनं क्रियते। जर्मनी देशस्य 14 विश्वविद्यालयेषु पृथक् पृथक् संस्कृतस्य अध्ययनं क्रियते। तथा च सम्प्रति विश्वस्य 17 देशेषु संस्कृतस्य पाठनं क्रियते। संस्कृत शिक्षणाय नासा वैज्ञानिकानां कृते 15 दिवसीय शिक्षणवर्गाः चलन्ति। सूरीनाम राष्ट्रपतिना संस्कृतेन शपथ ग्रहण अनन्तरं न्यूजीलैंड देशस्य हैमिल्टन प्रान्तस्य सद्यः निर्वाचितः संसद सदस्यः संस्कृतेन शपथं कृतवान्। कृत्रिम बुद्धि अर्थात् AI कृते अपि सर्वाधिकम् उपयोगी भाषा संस्कृत भाषा अस्ति। संस्कृतं चैट GPT तथा गूगल ट्रांसलेट इत्यत्रापि उपलभ्यते। अनन्तरं नासा मुक्ततया स्वीकरोति यत् सर्वासु भाषासु संस्कृतभाषा एव स्पष्टतया भाषा अस्ति। कोडिंग करणाय संस्कृतभाषा सर्वाधिकम् उपयुक्ता भाषा अस्ति। 1987 तमे वर्षे फोर्ब्स पत्रिकायां संगणकं सर्वाधिकम् उपयोगी भाषा उद्घोषितं संस्कृतभाषाम्। बृहत्तमानानि वस्तूनि न्यूनशब्देषु सम्प्रेषयितुं विशिष्टता अस्ति संस्कृतभाषायाम्। संस्कृतस्य धैर्यस्य गम्भीरस्य च आध्यात्मिक ज्ञानस्य गम्भीरतायाः कारणात् अनेके वैदेशीयाः पर्यटकाः भारतम् आगत्य भारतस्य अध्यात्मं स्वीकुर्वन्ति। एवं प्रकारेण सम्प्रति भवद्भिः श्रुता वार्ता यस्य विषयः आसीत् विदेशेषु संस्कृतस्य प्रतिष्ठा। वार्ताकारः च आसीत् सचिन कुमार खण्डेलवाला। अनेनैव सह अद्यतनीय वार्ता सम्पन्ना जाता। नमस्करोमि।